कौपीन पंचकम वेदांत वाक्येषु सदारमन्तो भिक्षान्न मात्रेण चतुष्टिमन्तः अशोकमन्तः करणे चरन्तः कौपीनवन्तः खलु भाग्यवन्तः मूलं तरो केवलमाश्रयन्तः पाणिद्वयं भोक्तु ममन्त्रयन्तः कन्थामिव श्रीवपिकुत्सयन्तः कौपीनवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिमन्तः सुशान्तः सर्वेन्द्रियवृत्तिमन्तः अहर्निशं ब्रह्मसुखे रमन्तः कौपीनवन्तः खलु भाग्यवन्तः देहादिभावं परिवर्तयन्तः स्वात्मानमात्मन्यवलोकयन्तः नान्तं न मध्यं न बहिः स्मरन्तः कौपीनवन्तः खलु भाग्यवन्तः ब्रह्माक्षरं पावनमुच्चरन्तो ब्रह्माहमस्मीति विभावयन्तः भिक्षासिनो दिक्षु परिभ्रमन्तः कौपीनवन्तः खलु भाग्यवन्तः इति श्रीमत्शङ्कराचार्यकृत कौपीनपञ्चकं सम्पूर्णम्।